हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaaya. Sriman Narayaniyam Dashakam 31 Sloka 10. Darpa Uchchityai. Darpa Uchchityai Vihitam Akhilam. Vihitam Akhilam. Darpochityai Vihitam Akhilam. Darpochityai Vihitam Akhilam. Daitya Siddhaha Asi Punyaihi. Daitya Siddhaha Asi Punyaihi. दैत्य सिद्धोसि पुण्यैः. दैत्य सिद्धोसि पुण्यैः. दर्पोच्छित्यै विहितमखिलं दैत्य सिद्धोसि पुण्यैः. दर्पोच्छित्यै विहितमखिलं दैत्य सिद्धोसि पुण्यैः. लोकः ते अस्तु. लोकः ते अस्तु. लोकस्ते अस्तु. लोकस्ते अस्तु. त्रिदिव विजयी वासव त्वम्. त्रिदिव विजयी वासव त्वं च पश्चात्. च पश्चात्. लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात्. लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात्. दर्पोच्छित्यै विहितमखिलं दैत्यसिद्धोसि पुण्यैः. लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात्. दर्पोच्छित्यै विहितमखिलं दैत्यसिद्धोसि पुण्यैः. लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात्. मत् सायुज्यं भज च पुनः. मत् सायुज्यं भज च पुनः. इति अन्वगृह्णाः बलिं तम्. इति अन्वगृह्णाः बलिं तम्. इत्यन्वगृह्णा बलिं तम्. इत्यन्वगृह्णा बलिं तम्. मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिं तम्. मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिं तम्. विप्रैः सन्तानित मखवरः. विप्रैः सन्तानित मखवरः. पाहि वातालयेश. पाहि वातालयेश. विप्रैः सन्तानितमखवरः पाहि वातालयेश. विप्रैः सन्तानितमखवरः पाहि वातालयेश. मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिं तम्. विप्रैः सन्तानितमखवरः पाहि वातालयेश. मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिं तम्. विप्रैः सन्तानितमखवरः पाहि वातालयेश. दर्पोच्छित्यै विहितमखिलं दैत्यसिद्धोसि पुण्यैः. लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात्. मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिं तम्. विप्रैः सन्तानितमखवरः पाहि वातालयेश. दर्पोच्छित्यै विहितमखिलं दैत्यसिद्धोसि पुण्यैः. लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात्. मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिं त्वम्. विप्रैः सन्तानितमखवरः पाहि वातालयेश. दर्पोच्छित्यै विहितमखिलं दैत्यसिद्धोसि पुण्यैः. लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात्. मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिं तम्. विप्रैः सन्तानितमखवरः पाहि वातालयेश. दर्पोच्छित्यै विहितमखिलं दैत्यसिद्धोसि पुण्यैः. लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात्. मत्सायुज्यं भज च पुनरित्यन्वगृह्णा
नित्यन्वगृह्णाबलिं तं विप्रैः सन्तानितमकवरः पाहि वातालयेश।